कूपमण्डूकः। रामदुर्गस्थः गोपालः बन्धुषुः अत्यन्तम् आदरवान् आसीत्। तस्य पत्नी श्यामला अपि गृहागतान् अतिथीन् अत्यन्तं सौहार्देन सत्करोति स्म। अतः एतयोः दाम्पत्योः विषये बान्धवाः अपि प्रीतिमन्तः आसन्। सोमदुर्गे साम्बशिवः नाम कश्चन युवकः आसीत्। सः धनवान् आसीत्, किन्तु कूपमण्डूकः। तस्य चिन्तनम् आसीत् यत् सोमदुर्गसदृशं नगरम् एव नास्ति इति। मद्बान्धवेभ्यः श्रेष्ठाः जनाः लोके अन्ये न सन्ति एव इत्यपि चिन्तयति स्म सः। एतस्याः पूर्वाग्रहबुद्धेः कारणतः एव सः अनेकवर्षपर्यन्तम् अविवाहितः एव आसीत्। अन्ते सः शरण्यानामिकां कन्यां परिणीतवान्। शरण्या अत्यन्तं कुशला, बुद्धिमती, रूपवती च आसीत्। विवाहानन्तरं केषुचित् एव दिनेषु सा पत्युः स्वभावादिकं सर्वं ज्ञातवती। अथ कदाचित् शरण्या चिन्तितवती, यदि एषः बाह्यप्रपञ्चं न पश्यति तर्हि एतस्य पूर्वाग्रहः न अपगमिष्यति इति। रामदुर्गस्थः गोपालः तस्याः दूरबन्धुः आसीत्। तस्य समीपं नीतं चेत् एषः कदाचित् परिवर्तितः भवेत् इति आलोच्य सा कदाचित् पतिम् उद्दिश्य रामदुर्गं गत्वा आगच्छाव इत्युक्तवती। किन्तु गोपालः एतं प्रस्तावं न अङ्गीकृतवान्। तदा शरण्या रामदुर्गं सोमदुर्गात् अपि श्रेष्ठं बृहत् च अस्ति। तत्र गोपालः नाम कश्चन मम ज्येष्ठपितृव्यस्य पुत्रः अस्ति। सः यावन्तं विषयं जानाति तावन्तं विषयं प्रायः अन्यः कोऽपि न जानाति इति जनाः वदन्ति। यदि भवान् तत्र गच्छेत् तर्हि भवतोः कतरः श्रेष्ठः इत्येषः अंशः निरूपितः भवेत् इति उक्तवती। एवं तया साम्बशिवस्य मनसि स्पर्धाभावना जागरिता। अतः अनन्तरदिने एव गोपालः पत्न्या सह रामदुर्गं प्रति प्रस्थितः। श्यामला, गोपालः च साम्बशिवं तत्पत्नीं शरण्यां च महता आदरेण स्वागतीकृतवन्तौ। श्यामला रुचिकरं पायसम् अपि सज्जीकृतवती। शरण्या पायसस्य रुचिम् अभिनन्दितवती। साम्बशिवः तु मुखं विकृतं कृत्वा पायसं महिष्याः क्षीरेण युक्तं भवेत्, तस्मिन् च सोमदुर्गस्य एव भल्लातकबीजं स्थापनीयम्, तच्च मम मातुः हस्तेन एव सिद्धं स्यात्, तदा एव तस्य रुचिः अनुपमा स्यात् इति उक्तवान्। तदा श्यामलायाः मुखं म्लानम् अभवत्, किन्तु गोपालः विषयान्तरं प्रस्तुतीकृत्य आवुत्त, भवान् परोक्षतया अस्मान् स्वग्रामं प्रति निमन्त्रयन् अस्ति। वयं यदि तत्र आगच्छेम तर्हि केवलेन पायसेन तृप्ताः न भवेम। भवतः मातुः हस्तेन नानाविधभक्ष्याणि कारयिष्यामः इति उक्तवान्। तस्मिन् दिने रात्रौ गोपालः अतिथ्योः कृते शाल्मलीतूलनिर्मितां शय्यां सज्जीकृतवान्। तां दृष्ट्वा साम्बशिवः पुनः अतृप्तः सन्। यदा वायुमण्डलम् उष्णं भवति तदा शाल्मलीतूलनिर्मिताः शय्याः योग्याः न भवन्ति। अस्माकं नगरे तु शरीरहितकारी नूतनः शीतकार्पासः लभ्यते। तेन निर्मितायाः शय्यायाः उपयोगं कुर्मः वयं ग्रीष्मकाले इति उक्तवान्। एतत् वचनं श्रुत्वा गोपालः अपि खिन्नः अभवत्। एतत् ज्ञात्वा शरण्या गोपालं पृथक् आहूय, भ्रातः, भवान् तु अन्येषां गुणान् प्रकाशयति। मम भर्ता तु अन्यान् सर्वदा दूषयन् भवति। भवान् तं परिवर्तयति इति विश्वासेन एव अहम् अत्र तम् आनीतवती अस्मि।
केनापि उपायेन कृपया तं परिवर्तयतु इति निवेदितवती। एतत् श्रुत्वा गोपालः, भगिनी, अलं चिन्तया, भवती पत्युः वास्तवभावम् उक्त्वा उपकारम् एव कृतवती। अग्रे किं करणीयम् इति अहं चिन्तयिष्यामि इति अवदत्। अनन्तरदिने गोपालः साम्बशिवेन सह सम्भाषणं कुर्वन् बन्धोः मुकुन्दस्य परिचयम् उक्त्वा मुकुन्दः स्वस्य पुत्र्याः विवाहं निर्वर्तितवान्। तदा अहं 500 रूप्यकाणि दत्तवान्। यदा मुकुन्दस्य गृहम् अग्निना दग्धं तदापि अहं काष्ठादीनि विनामूल्यं दत्तवान्। यदा च तस्य अनारोग्यम् अभवत् तदापि अहम् औषधादिकं दापयितुं साहाय्यं कृतवान्। तथापि सः मां न स्मरति। तस्य गृहं गत्वा आगच्छाव इति वदन् साम्बशिवं मुकुन्दस्य गृहं नीतवान्। मुकुन्दः गोपालस्य विषये आदरं न प्रकटितवान्। तम् अविगणय्य साम्बशिवेन सह एव सम्यक् सम्भाषणं कृतवान्। यद्यपि गोपालः एव विनयेन अनेकवारं सम्भाषणं कर्तुं प्रयत्नं कृतवान्, तथापि मुकुन्दः औदासीन्यं प्रदर्शितवान्। किन्तु यदा गोपालः ततः प्रस्थितः तदा श्वः अहं वृषभद्वयं क्रेतुम् इच्छामि। तदर्थं 25,000 रूप्यकाणि भवता दातव्यानि। न दीयते इति न वक्तव्यम् इति आज्ञास्वरेण एव अवदत्। ततः निर्गतः गोपालः साम्बशिवम् अवदत्, ईदृशमित्राणां विषये मया कथं व्यवहर्तव्यम् इति भवान् एव वदतु इति। तदा साम्बशिवः क्षणकालम् आलोच्य, यदा अहं मुकुन्दं दृष्टवान् तदा मम ग्रामस्थः गोविन्दः मम स्मृतिपटलम् आगतः। अतः अहं मुकुन्दविषये किम् अपि न चिन्तितवान्। अन्यैः सह कथं व्यवहरणीयम् इति यः जानाति तस्य विषये सर्वे उत्तमतया एव व्यवहरन्ति। मम माता एतं विषयं मां सम्यक् शिक्षितवती अस्ति। इदानीं मम विषये पश्यतु, सर्वे सम्यक् एव व्यवहरन्ति, न कश्चन कलहः अस्ति इति उक्तवान्। नूनं भवान् समीचीनम् उपदेशं दत्तवान्, तदर्थम् अहं कृतज्ञः अस्मि इत्युक्तवान् गोपालः। अहं कीदृशम् उपदेशं कृतवान् इति आश्चर्येण पृष्टवान् साम्बशिवः। भवान् यथा व्यवहरति तथा एव मया अपि सर्वैः सह व्यवहरणीयम्। तदा न किञ्चित् बाधकम् इति किल भवतः आशयः इति अवदत् गोपालः। तदा सम्भ्रान्तः साम्बशिवः आम् आम् इत्युक्तवान्। अनन्तरं गोपालः आम्रवणं तस्मै प्रदर्श्य, अत्र ग्रामे तृणैः पर्णादिभिः च गोभरं साधयन्ति। एषः नूतनः गोभरः आम्रफलानि अधिकतया वर्धयन्ति। तेन आम्रस्य रुचिः अपि अनुपमा भवति इति अवदत्। एतत् श्रुत्वा साम्बशिवः तृणपर्णादिभिः निर्मितस्य गोभरस्य उपयोगतः अर्बुदरोगः भवितुम् अर्हति इति श्रूयते। अतः अस्माकं ग्रामे रासायनिकगोभरस्य उपयोगः क्रियते सर्वैः अपि। तेन फलादीनां रुचिः अपि वर्धते इति वदन् गोपालस्य आशयं खण्डितवान्। गोपालः ततः तं वस्त्राणाम् आपणं नीतवान्। रामनगरस्य देवस्थानानि, प्रेक्षणीयस्थलानि चापि दर्शितवान्। किन्तु साम्बशिवः कस्यापि दर्शने विशेषासक्तिं न प्रदर्शितवान्। तस्य पत्नी शरण्या तावत् सर्वं दृष्ट्वा आनन्देन प्रशंसति स्म। किन्तु साम्बशिवः पुनः पुनः दुरभिमानेन स्वनगरस्य सौन्दर्यम् एव वर्णयति स्म। रामदुर्गस्य सौन्दर्यं सः न इष्टवान् एव। केषाञ्चित् दिनानाम् अनन्तरं साम्बशिवः पत्न्या सह स्वनगरं गन्तुम् उद्युक्तः। तदा शरण्या गोपालं तत्पत्नीं च उद्दिश्य, भवतोः आतिथ्यं समीचीनम् आसीत्, न कदापि भवन्तौ विस्मरामः। भवतोः नगरं नूनम् अतीव सुन्दरम् अस्ति।
अत्र आगत्य अहं बहु सन्तुष्टा अस्मि इति अवदत्। तदा गोपालः भवती एतत् सर्वं पत्ये निवेदयतु, पुनः यदा भवती आगमिष्यति तेन सह एव आगच्छतु इति उक्तवान्। तदा चकिता सा पृष्टवती, मम आर्यपुत्रः इदानीम् आगतः अस्ति एव खलु इति। तदा गोपालः उच्चैः हसन्, अहं न तथा चिन्तयामि, सः सोमदुर्गं त्यक्त्वा कदापि न आगतवान् एव इति उक्तवान्। तच्छ्रुत्वा दिग्भ्रान्तस्य साम्बशिवस्य मनसि एवं भावना उत्पन्ना, रामदुर्गे यदा अहं पदार्थान् स्थलानि च पश्यामि स्म तदा सर्वदा केवलं सोमदुर्गमेव स्मरामि स्म, अतः एव एषः एवं वदति इति। अतः अत्र मम आगमनं व्यर्थम् एव अभवत् इति चिन्तितवान् सः। अनन्तरं स्वग्रामं गतः साम्बशिवः कालान्तरे किञ्चित् किञ्चित् स्वस्य स्वभावस्य परिवर्तनं कर्तुं प्रयत्नं कृतवान्। अज्ञातं ज्ञातुम् अपि प्रयत्नं कृतवान् सः। एवं तस्मिन् परिवर्तनं दृष्ट्वा पत्नी शरण्या अत्यन्तं सन्तुष्टा अभवत्। कथा समाप्ता।